ओम व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशुभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। पूर्वदिने उपदेशे जनुनासिक इति सूत्रस्थं यत् भाष्यं तस्य व्याख्यानं सञ्जातं। तत्र अनेके विचाराः भगवतः भाष्यकारस्य एवं भगवतः कात्यायनस्य समागतः। तत्र सामान्येन प्रश्नः उत्थितः उपदेशः इति किमर्थं, तत्र समाधानमपि दत्तमासीत्। अनन्तरं भगवान् भाष्यकारः उक्तवान् यत् अत्र शब्दद्वयम् उपदेशशब्दः उद्देशशब्दः तत्र प्रत्यक्षमाख्यानम् उपदेशः गुणैः प्राप्नम् उद्देशः इत्यपि उक्तवान्। अनन्तरम् अत्र कस्य ग्रहणं करणीयम् इति विषयेपि तत्र विचारः सञ्जातः। अनन्तरं वार्तिककारः संज्ञायां सर्वप्रसंगो विशेषात् इति रीत्या उद्देशोपदेशयोः व्यवहारे संकीर्णताम् उपवर्ण्य अग्रे तत्र विचारं कृतवान् यत् तर्हि कथम् एतेषाम् उपदेशसंज्ञा भवितुमर्हति। अत्र उच्यते यत्र इत संज्ञा करणीया भवति तस्य किंचित् प्रयोजनमपि भवेत्। प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते इति रीत्या अत्र उद्देशस्थानां शब्दानां विषये इत्संज्ञायाः प्रवृत्तिरेव न स्यात्, उपदेशे इत्यत्रैव प्रवृत्तिर्भविष्यति। किन्तु वार्तिककारः सिद्धन्तुपदेशेन अनुनासिकवचनात् इति रीत्या अत्र करणे घय प्रत्यय विषये विचार्य अनन्तरम् उच्यते करणे घयः दुर्लभत्वात् अत्र करणे ल्युट् भविष्यति उपदेशने जरुनासिकम् इति सूत्रस्वरूपं स्यात्। भाष्यकारः कथयति कार्यं तु सिद्ध्यति किन्तु सूत्रस्य भेदः भविष्यति। एवं रूपेण कश्चन तत्र विचारः सञ्जातः। अग्रे तस्य समाधानं दत्तम्। उपदेशे इत्यत्र करणे घय वर्तते। यद्यपि अत्र एतस्य वादः ल्युट् भवति तथापि अकर्तृचकारके संज्ञायाम् इति न भविष्यति, किन्तु हलस्य इति सूत्रेण बाहुल्कात् भविष्यति। अनन्तरं सर्वं संसाध्य भाष्यकारः कथयति तत्र प्रत्यल्युटो बहुलम् इत्येवमत्र घञ् भविष्यति उपदेशजनासिके, अर्थात् बाहुल्कात् असंज्ञायामपि घञ् भविष्यति। एवं रूपेण बाहुल्कात् घञ् प्रत्ययस्य विषये भाष्यकारः उक्तवान्। सामान्येन अत्र घञ् प्रत्ययः भावे गृह्यते इति पूर्वं तथा संसारितं भगवता भाष्यकारेण। एतस्मिन् विषये भूयान् विचारः प्रौढमनोरमायां लघुशब्देन्दुशेखरे च विद्यते। अतः
तत्रत्योपि ग्रन्थः एतस्मिन् प्रसंगे तत्र अध्येतव्यः इति कृत्वा अस्माभिः अद्य उपदेशे जर्नासिक इति सूत्रस्थं यत् प्रौढमनोरमा ग्रन्थस्य तत्र स्वरूपं वर्तते तत् उच्यते अस्माभिः। यद्यपि अत्र उपदेश शब्दे अत्र करणघयन्तः उपदेश शब्दः अथवा भावघयन्तः उपदेश शब्दः इति विषये उपदेशे जर्नासिक सूत्र व्याख्यान प्रसंगे प्रौढमनोरमाकारोऽपि न कृतवान्, तथापि ततः पूर्वमेव उपदेश आद्योच्चारणम् इति यः कौमुदी ग्रन्थः तस्य व्याख्यान प्रसंगे अयं विषयः व्याख्यातः वर्तते। अत्रोच्यते आद्योच्चारणम्। आद्योच्चारणम् इत्यत्र आद्यत्वं नाम किम् इति विषये विद्वांसः तत्र व्याख्यातवन्तः यत् अज्ञात स्वस्वरूप ज्ञापकत्वम्। यत् स्वरूपम् अज्ञातं वर्तते तस्य ज्ञापकत्वमेव येन क्रियते सः उपदेशः। अज्ञात स्वस्वरूप ज्ञापकत्वम् उपदेश आद्यत्वम् इति तत्र उच्यते। एतस्य व्याख्यानं किंचित भिन्नतया कैश्चित् विद्वद्भिः कृतं। सुवृत्ति श्रावण प्रत्यक्ष विषयतावच्छेदक धर्मावच्छिन्न विधेयताक बोध प्रयोजकत्वम्। अर्थात यस्य यत्र आद्यत्वं गृह्यते स स्वपदार्थ, यथा आने मुख इत्यनेन मुख इति गृह्यते। तत्र सुवृत्ति श्रावण प्रत्यक्ष विषयता यस्य श्रवणं भवति तत्रैव मुख इत्यत्र वर्तते। तादृश विषयतावच्छेदक धर्मः कः वर्तते तर्हि मुक्तो तादृशी अनुपूर्वी तादृश धर्मावच्छिन्न विधेयता मुख इत्यत्र विधेयता प्रयोजकं वर्तते आनेमुख इति सूत्रम्। तो तादृश विधेयता प्रयोजकत्व अत्र मुख इत्यत्र सत्त्वात् तत्र आद्यत्वं वर्तते। फलतः तत्र तस्य तत्र आद्यत्वम् आदाय सः उपदेशत्वेन गृह्यते। तो सुवृत्ति श्रावण प्रत्यक्ष विषयतावच्छेदक धर्मावच्छिन्न विधेयताक बोध प्रयोजक, यतो हि मुख इति विधेयः भवति तद् विधेयता प्रयोजक यः बोधः मुखी इति रूपेण तादृश यत् स्वरूपं वर्तते मुख इत्यस्य तत्र आद्यत्वं वर्तते। आद्योच्चारणम् अपि तस्य अस्ति इति कृत्वा तत्र तस्य मुख इत्यत्र ककारस्य मुख इत्यत्र उकारस्य च इति संज्ञा भवति। एवं रूपेण तत्र अत्र आद्यत्वं वर्तते। अत्र प्रौढमनोरमाकारः कथयति यद्यपि उपदिश्यते अनेन इति करणव्युत्पत्त्या शास्त्रम् उपदेशः इति भाष्यवृत्त्यादिषु व्याख्यातम्। भाष्यवृत्त्यादिषु अर्थात् उपदेशने जरुनासिक उपदेशने इति अत्र सिद्धन्तु उपदेशने नुनासिक वचनात् इति विषये तत्र वार्तिकृता तस्य व्याख्यानं कुर्वतः भाष्यकारस्य एवं वृत्त्यादि ग्रन्थेपि तथा व्याख्यानं वर्तते तस्य। अत्र कथयति भट्टोजीदीक्षितः तथापि तत्प्रौढिवादमात्रम्। प्रौढिवादमात्रम् इत्यस्य कथनस्य आशयः अयमेव वर्तते यत्र तत्र करणे ल्युट् ग्रहणस्य आवश्यकता नास्ति। बाहुल्कात् प्रत्यय लुटो बहुलम् इति सूत्रेण बाहुल्कात् तत्र असंज्ञायामपि घय प्रत्ययः सुलभः भवितुम् अर्हति इति कृत्वा
तद् व्याख्यानम् इत्थमस्ति यत् करणे घयः तत्र असंभवः नास्ति, दुर्लभः भवितुमर्हति। एवं रूपेण तथा व्याख्यातं तत्प्रौढिवाद मात्रम्, अर्थात् केवलं तस्य तत्र करणेपि घय प्रत्ययः भवितुमर्हति इति प्रौढ्या ज्ञापनार्थं तत्प्रौढिवाद मात्रेण विद्यते। भट्टोजीदीक्षितः कथयति कर्णः करणे अर्थे घयः दुर्लभः, यतो हि यत्र कर्णे घय प्रत्ययस्य विधानं भवति तत्र ल्युट् प्रत्ययः तस्य बाधकः भवति। यद्यपि पुंसंज्ञायां घः प्रायेण इति सूत्रेण घः प्रत्ययस्य विधानं भवति, किन्तु उपदेश इति संज्ञा नास्ति, अस्मात् हेतोः अत्र घः प्रत्ययस्यापि विधानं न भवितुमर्हति। चेदुच्यते प्रायेण संज्ञायाम्, अर्थात् संज्ञायां प्रायेण भवति, असंज्ञायां तत्र भवति। तेन यदा प्रायः संज्ञायां भवति तर्हि असंज्ञायां भवति इति कृत्वा तथा व्याख्यान स्वीकारे घ प्रत्ययः तत्र सुलभः भवितुमर्हति इति विषये भट्टोजीदीक्षितः व्याख्याति प्रायेण संज्ञामिति व्याख्यानस्य क्लिष्टत्वात् इत्युक्ते अतथा व्याख्यानं भवितुमर्हति। भाष्यकारः अपि तथैव कथयति न हि उपाधिर्भवति। भाष्यकारः एतस्मिन् विषये तत्र शब्दद्वयं कथितवान्। न हि उपाधिर्भवति विशेषणस्य वा विशेषण, उपाधेः उपाधि कश्चित् न भवति, विशेषणस्य विशेषणमपि न भवति। अतः अत्र करणे घय ग्रहणस्य आवश्यकता नास्ति। अनया रीत्या तत्र भाष्यकारेण करणे घय विषये तत्र अवहेलना कृता, किन्तु कथञ्चित् कस्यचित् अयम् आशय यत् करणे घया तर्हि कृत्यल्युटो बहुनिति बाहुल्कात् असंज्ञायामपि घय प्रत्ययः सुलभः भवितुमर्हति एवं रूपेण प्रतिपादितः। अत एव घा बातः हलश्च इति घय अपि इह न, हलस्य सूत्रेण अपि घय प्रत्ययः न भवति, यतो हि तत्र घय प्रत्यय तथा स्वीकारे करणे अर्थे तत्र सः उपाधिरेव स्यात्। उपाधिर्न भवति यत् कथनं भगवतः भाष्यकारस्य, तस्य तत्र अवहेलना स्यात्। तत्र बाहुलकात् यत् स्वीकारः वर्तते घय प्रत्ययस्य तत्र व्याख्याति भट्टोजीदीक्षितः बाहुलकं तु अगतिगति, अर्थात् यदा केनापि सूत्र विशेषेण तत्कार्यं निसिध्यते तदा बाहुलकम् आश्रयते। अतः अनया रीत्या तत्र तथा व्याख्यानं विहितम्। अत्र यः एतस्य प्रौढ मनोरमा ग्रन्थस्य व्याख्याता भवति आचार्यः हरिदीक्षितः, सः शब्दरत्ने किमपि व्याख्याति, सः भाष्यग्रन्थमेव प्रयच्छति। भाष्यवृत्त्यादिषु व्याख्यातम् इत्यत्र उपदेश इति किम् अपः प्रत्यक्षमानम् उपदेशः गुणैः प्राप्तम् उद्देशः नासौ उपदेशः इत्युक्ता उद्देशयोर्लोकव्यवहारेण संकीर्णत्वम् आशंक्य उपदेशने जन्नासिक इति वार्तिक कृत दर्शित न्यासस्य खंडनाय उपदेश इति करणे घय उपदिश्यते अनेन इत्युक्तं तत्र तच्च शास्त्रं शासनकरणं प्रत्यासत्य एतशास्त्रीय धात्वागम प्रातिपदिक प्रत्याहार सूत्र प्रत्यादेश रूपम एवं रूपेण तस्य व्याख्यानं तत्र कृतं वर्तते। प्रौढिमात्रम् इत्यस्य कथनस्य व्याख्यानं विदधाति वार्तिकृत उक्त न्यासीयार्थस्य कथञ्चित् सूत्रतोऽपि लाभसम्भवात् न्यासान्तर प्रवृत्तिस्ते वृथैव इति प्रौढ्या बोधयितुं
तत्र एवं बाधः अर्थात तत्र करणे ल्युडं विधाय तत्र उपदेशने जो नास्ति कि इति न्यासस्य स्थाने तत्र बाहुल्कात् करणे घयं विधाय तथापि तव कथनस्य आशयस्य संपूर्ति भवितुमर्हति इति उक्तवान्। करणे घयः दुर्लभत्वात् इति विषये व्याख्याति अकर्तरिच कारके संज्ञा संज्ञामित्यस्य प्रायिकत्वात् तत्प्राप्ति इति भवितुमर्हति किन्तु तथा व्याख्यानम् अनुचितं वर्तते इति व्याख्यातवान्। वासरूप विधिस्तु तल्युट् तुमुलफलार्थेषु प्रतिषेधः। वासरूप विधि इत्यत्र तथा व्याख्यानं न भवितुमर्हति यत्र ल्युट् तुमुलफलार्थेषु वासरूप विधेः प्रतिषेधः। अतः ल्युट् विषये वासरूपो स्त्रियां सूत्रस्य प्रवृत्तिर्न भवितुमर्हति। न च तत्र साहचर्येण भाव ल्युट् एव ग्रहणं चेदुच्यते यतो हि यत्ता प्रत्ययः तुमुन् प्रत्ययः कलर्थः प्रत्ययते भावे भवन्ति कर्मणि वा भवन्ति। अतः करण ल्युट् विषये वासरूप विधेः प्रवृत्तिर्न भवितुमर्हति। तत्र भाव ल्युट् विषये प्रवृत्तिर्न भवितुमर्हति किन्तु तत्र करणे ल्युट् विषये प्रवृत्ति भवितुमर्हति साहचर्यात् इति कथनस्य आशयः। तत्रोचते ईषत्पानः सोमो भवतः अत्र कर्मणि खल न इति भाष्य प्रामाण्येन अत्र साहचर्यस्य आश्रयणं नास्ति इति व्याख्यातवान् हरिदीक्षितः। गुणप्रधानसन्निधौ प्रधानस्य विशेषणे साकांक्षे इतरान्वयः तस्य अयुक्तः इति तत्र क्लेशः। भाष्यकृता अवहेलनाच्च नैपाधिरुपाधिर्भवत् इत्यादिना भाष्यकृता अवहेलनाच्च इत्यस्य व्याख्यानं विदधाति। एवञ्च उभय प्राप्तौ कर्मणि नियमात् न कर्तरि षष्ठी तत्र कर्तरि षष्ठी नास्ति। अवहेलनाच्च इत्यत्र चकारस्य कथनस्य कः आशयः जो हेतौ यतो अवहेलनम् अतः क्लिष्टत्वम्। अर्थात भाष्यकारेण यदा तस्य अवहेलना कृता पुनः तस्य स्थापनस्य आवश्यकता नासीत्। ल्युडपवादश्चेत् घापादर्थात् ल्युडपवादोऽपि घ वर्तते तत्रापि संज्ञायाम् इत्यनुवृत्तेः सत्वात् अत्र घो न भवति। अत्र अगतिक गति इत्यस्मिन् विषये विचारः वर्तते। अत्र न च खनो घ च इति घ विधानम् अन्यतः अपि इत्याकर् स्पष्टं तेन अत्र घे सिद्ध्यति इति भवितुमर्हति एवं रूपेण व्याख्यानं कृतं यथा खनो घ च इति सूत्रे घ विधानम् अन्यतः अपि भवति एवं रीत्या अत्रापि असंज्ञामपि घ प्रत्ययः स्यात् इति प्रश्नः। तत्र उक्तं तस्यापि अगतिकत्वः अयमपि विचारः अगतिकगतिकः वर्तते अतः तस्य आश्रयणं न करणीयम्। भगः पदम् इत्यत्र च घित्वफलं तत्रैव तत्प्रवृत्तेः अर्थात भगः पदम् इति यदुदाहरणं दत्तम् अर्थात घित्करणस्य यत्र प्रयोजनं भवितुमर्हति घित्वादिकं तत्रैव घः प्रवृत्तिर्भवति। अत्र उपदे पूर्वगतिशब्दसर्जने धातोः चेत् घ प्रत्ययः क्रियते तर्हि घ प्रत्यय विधानेपि तत्र घित्करणस्य न कश्चन उपयोगः इति कृत्वा तत्र घ प्रवृत्तिः न भवितुमर्हति इत्येव रूपेण अत्र संसाधितं हरिदीक्षितेन। पदस्य घयर्थे केन सिद्धे नैतदुदाहरणम् अर्थात अत्र घयर्थे को विधान इति विधानेन तस्य भवितुमर्हति तत्र आवश्यकं नास्ति किन्तु क्वचित्कं वाक्यं तत् एकिंच उच्चार ही वर्णना उपदिष्टा मे वर्णः इत्यादि भाष्य उपदेश शब्दस्य उच्चारणार्थकत्वं स्वीकृत्य अत्र भावघयन्तः उपदेश शब्दः इति एवं उच्चारितं। संकीर्ण लोक व्यवहार से लक्षणया अपि व्युत्पत्त्या भावे घई बाधका भाव अर्थात अत्र भाव अभावार्थे एव घ प्रत्यय स्वीकरणीयः
उपदेश शब्दस्य प्रत्ययादि परत्वे तस्यैव हलन्त्यमित्यत्रेण अन्वयेन यत्किञ्चित् समुदायान्त्यस्य वारण संभवे तदर्थम अंतग्रहण सामर्थ्यादि वर्णन क्लेशा भाष्यकृतः व्यर्थः स्यात् इति बोध्यम्। उद्देश्य शब्दस्य चेत धातु सूत्र गुणोणादि वाक्यलिंगानुसयतेषां चतुर्ग्रहणं स्यात् तर्हि हलन्त्यम् इत्यत्रेण तस्यैव अन्वयेन यत्किञ्चित् समुदायान्त्यस्य वारण संभवेन तदर्थम अंतग्रहण सामर्थ्यादि वर्णन विचारः यथा तत्र हलन्त्यति सूत्रे आगतः भाष्यकारेण कृतः वर्तते स व्यर्थः स्यात्। एवं उद्देश्यस्य प्राधिकरणोपदेशः इति तत्स्थले भाष्यवाक्ये आदेच उपदेशेषिति सूत्रे च भाष्यकारोऽपि एतस्मिन् विषये तत्र भावभयन्तमेव उपदेश शब्दं स्वीचकार एवं रूपेण वर्णितं वर्तते। किन्तु प्रश्नः भवति धातुसूत्र गणोणादि वाक्यलिंगानुशासनम् आगम प्रत्योपदेशाः उपदेशाः प्रकीर्तिताः यद् एते सन्ति उपदेश शब्देन एतेषां ग्रहणं भवति तर्हि भावघयन्त उपदेश शब्द स्वीकारे धातुसूत्रादीनां कथं तत्र ग्रहणं भवितुमर्हेत् इति प्रश्नः जागर्ति। तस्मिन् विषये विचारं प्रस्तौति प्रौढमनोरमकार यत्तु धातुसूत्रे इत्यादि वदन्ति यच्च व्याचक्षते करण वितुपत्या पूर्वार्धोपात्तानाम् उपदेशं कर्म व्युत्पत्ता तु आगमादीनां उणादि लिंगानुशासनोरपि सूत्रत्वात् सिद्धे पृथग उपादानं गोबलिवर्धन्यायेन इति एवं गणत्वादेव सिद्धे धातोरपि इत्यादि। एवं अत्र विचारः भवति यत् धातुसूत्र गुणोणादि वाक्यलिंगानुशासनम् आगम प्रत्यादेश उपदेशः प्रकीर्तितः इति ये स्वीकुर्वन्ति ते कथयन्ति करणव्युत्पत्त्या तु पूर्वार्धोपात्तानाम् अर्थात् धातुसूत्र गुणोणादि वाक्यलिंगानुशासनम् एतेषां ग्रहणं भवति। कर्मव्युत्पत्त्या आगम प्रत्यादेशः एतेषां ग्रहणं भवति। उपदिश्यते यः स उपदेशः उपदिश्यते अनेन उपदेशः धातुसूत्र गुणोणादि इत्येषां ग्रहणं भवति। कर्मव्युत्पत्त्या अर्थात उपदिश्यते यः स उपदेशः इति आगम प्रत्यादीनां ग्रहणं भवति। एवं स्वीकारेऽपि तत्र उणादि लिंगानुशासनानां ग्रहणं कथं वर्तते यतोहि तत्रापि सूत्राणि एव सन्ति तर्हि सूत्रत्वेन तेषामेव ग्रहणं स्यात्। लिंगानुशासनयोः तत्र गणना कथं कृता वर्तते एतस्मिन् विषये उच्यते गोबलिवर्धन्याय। सर्वे गावः आगताः बलिवर्दोऽपि आगतः यद्यपि बलिवर्देऽपि गोत्वं वर्तते गोपदेन तस्यापि ग्रहणं भवति तथापि अनेन तत्र बलिवर्दोऽपि आगतः इति कथनं कथं वर्तते यथा तत्र तस्य तत्र वैशिष्ट्यबोधनाय बलिवर्दोऽपि आगतः इति कथनं वर्तते लोके तथैव लिंगानुशासनेऽपि सूत्रात् किञ्चित् भिन्नस्वरूप तत्र वैशिष्ट्यबोधनाय लिंगानुशासनोरपि तत्र कीर्तनं पृथक्तया कृतं वर्तते इति एतस्य व्याख्यानं सञ्जातम्। एतस्मिन् विषये भट्टोजीदीक्षितः तत्र स्वकीयं पक्षं स्थापयति। अत्रेदं किम किम येषाम् उपदेशसंज्ञा उत योगपात्रम् एतेषां धात्वादीनां किम उपदेश इति संज्ञा भवति अथवा उपदिश्यते अनेन उपदेश इति योग शक्त्या तेषां ग्रहणं भवति। एवं उपदिश्यते असौ उपदेश इति कर्मव्युत्पत्त्या तेषां ग्रहणं भवति। अत्र कः अभिप्रायः इति प्रश्नः। चेत् आद्यः एतेषाम् उपदेशसंज्ञा इति स्वीक्रियते तर्हि उचितं नास्ति। नाद्यः संज्ञायाः शास्त्रकारैः अनुक्ते यत्र अस्मत्कृता या संज्ञा स न गृह्यते शास्त्रकृता या संज्ञा स गृह्यते। अत्र शास्त्रकारैः कैश्चित् उपदेश इति संज्ञा केनापि सूत्रेण नोक्ता वर्तते अतः इयं संज्ञा उपदेश इति न वक्तुं शक्यते। असंज्ञात्वात् अत्र घ प्रत्ययोऽपि न भवितुमर्हति इति भाष्योक्तेः सत्त्वात् अत्र घ प्रत्ययो न भवति। अस्मदाधिकृत संज्ञायाः शास्त्र व्यवस्थापकत्वे अतिप्रसंगाच्च चेत् अस्माभिः कृता एषा संज्ञा स्यात् तर्हि तत्र
तेन तया संज्ञया च शास्त्र व्यवस्था उच्यते तर्हि तत्र अतिप्रसंगः स्यात् कस्य कृत संज्ञा केन कृत तत्र केन कृता संज्ञा ग्राह्य केन कृता नवा ग्राह्य अत्र उभयोः तत्र ग्रहणं तस्य प्रसंगे तत्र अतिव्याप्तिः स्यात् तस्मात् हेतोः अत्र अस्मत्कृता या संज्ञा सा न गृह्यते इति प्रतिपादितवान् भट्टोजीदीक्षितः। आमोमित्वम् अदन्तत्वात् इत्यादि स्वपर ग्रंथ विरोधात् तो आमः अमित्वम् अदन्तत्वात् इति यत् कथनं वर्तते भाष्यकारस्य तत्रापि स्वकृत विरोधः स्यात्। यतोहि अत्र अदन्तत्वात् इति कथनं वर्तते आमो अमित्वम् अदन्तत्वात् इत्यत्र स्वपर ग्रंथ विरोधत्वात् तो स्वपर ग्रंथ विरोधाचार तस्मिन् व्याख्यान परकः यः ग्रंथः तत्र विरोधः भविष्यति यतो आमा घटकः यः अकारः तस्य इत संज्ञा कथं प्राप्ता स्यात् न च सूत्रं न च आगमः इत्यादि रूपेण तत्र तादृशः विचारः वर्तते। न हि उत्सृष्टस्य अनुबन्धः आमः न प्रत्यय येन मित्वं स्यात्। उत्सृष्टानुबन्धः यस्य अनुबन्धस्य उत्सर्जनं सञ्जातम् एवं भूतः यः आम वर्तते आम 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 शब्दः वर्तते न स प्रत्ययः अर्थात् प्रत्यादित्वं तत्र किमपि नास्ति येन तस्य मित्वं स्यात्। अत्र अमित्व इति व्यवहारः कथं भवितुम् किञ्च एवं प्रत्ययविधौ पञ्चम्याः षष्ठी प्रकल्पकत्वे सनः सन्नेव आदेशः अस्ति इत्याशङ्क्य उपदेशाभावित संज्ञा न स्यात् इति भाष्यकारस्य कथनं वर्तते। कैयटस्य यत् कथनं वर्तते तस्य कथनस्यापि हानिः स्यात्। कथं तत्र सनः सनेव यदा भवति तर्हि सः सन् तत्र सः उपदेशस्तु तत्र आगम तत्र आदेशत्वेन तत् उपदेशत्वं तस्तेव तर्हि नकारस्य संज्ञा स्यात् तर्हि उपदेशाभावात् संज्ञा न स्यात् इति भाष्यकारस्य यत् कथनं यच्च व्याख्यानं कैयटस्य तस्य संगतिः कथं स्यात्। एवं च न धातुलोप आर्धातुक इति सूत्र विषये धातु ग्रहणं किम लूय लविता पूय पविता इति भाष्यम् उपदेश एव अनुबंध लोपे कृते ततो धातु संज्ञा इत्येवं परः कैयट ग्रंथस्य यः वर्तते तस्या विरोधः स्यात्। कथं विरोधः स्यात् तत्र यतोहि तत्र धातुत्वात् तत्र तत्र धातु संज्ञा लोपे कृते धातु संज्ञा भवति अत्र लोपः एव कथं स्यात् यतोहि धातु संज्ञायाः संज्ञा विधानात् पूर्वं तत्र धातुत्वेन लुय् इत्यस्य पुञ् इत्यस्य ग्रहणमेव न स्यात् तेन हलन्तमिति सूत्रस्य प्रवृत्तिरेव न स्यात् तर्हि कथमिति संज्ञा स्यात्। उपदेशे एव अनुबन्धलोपे कृते ततो धातु संज्ञा इति यत् कथनं वर्तते भाष्यकारस्य तत् विरुद्धेत। अपि च घसोरेद्धावभ्यासलोपश्च इति सूत्र लोपश्च इति वर्तते तत्र भाष्यकारः कथयति लोपश्च इत्यत्र द्विषकारकः निर्देशः वर्तते अत्र शकारद्वयं लोपः श श च तत्र द्वितीयः यः शकारः तस्य इति संज्ञा भवति अलुन्त्यस्य इति सूत्रेण तो अलुन्त्यस्य इति भाष्यकैयटादिकमपि विरुध्ये यतोहि शकारः तस्य इति संज्ञा कथं स्यात् स च धातु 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 सूत्रगुणोणादि वाक्यलिङ्गानुशासन इत्यादिषु मध्ये कुत्रापि एतस्य ग्रहणं नास्ति तर्हि एतस्यापि लोपः न स्यात्। अतः अत्र एतस्य तत्र संज्ञायाः स्वीकारे अत्र एवं तत्र दोषः वर्तते चेत् योगः स्वीक्रियते तत्रापि योगस्यैव पुरस्कारे परिगणनस्य आवश्यकता नास्ति धातुसूत्रे योगस्य यत्र संगति भवति तस्य ग्रहणं स्यात् अत्र परिगणनं किमर्थं तर्हि परिगणनमेव व्यर्थं वर्तते। किञ्च धात्वादिषु करणव्युत्पत्तिः आगमादिषु तत्र कर्मव्युत्पत्तिः अत्रापि वैषम्यं वर्तते तो वैषम्यस्यापि तस्य कथनं न भवितुम् अर्हति। एवं उपदेशता प्रयोजक धात्वादिरूप उपाध्यवच्छिन्नं विच्छिन्न समुदायांत्यम हल उपदेशता प्रयोग धातुत्वादि रूपोपाध्यवच्छिन्नम
तच्छिन्न समुदायस्य अन्त्यं हल इति यत् कथनं वर्तते भगवता भाष्यकारस्य तस्यापि विरोधः स्यात्। इत्थं पक्षद्वयेपि लिंगानुशासनस्य प्रकृत अनुपयोगाच्च अर्थात तस्य अवियोगिता नास्ति। तत्र किमपि सूत्रं न प्रवर्तते लिंगानुशासनविषये संज्ञाधिकारी विधानार्थम् अतः अनुपयोगः वर्तते। लोपस्य इति शकारस्य संग्रहोऽपि न भवितुमर्हति चेत् भावघयन्तः उपदेश शब्दः क्रियते तत्र लोपस्य इति उपदेशः अस्ति। फलतः अत्र उपदेशस्य अन्त्यस्य शकारसत्त्वस्य संज्ञा भवति तत्र लोपस्य विधानं संपूर्णस्य स्थाने क्रियते अलङ्कारस्य सर्वस्य ज्ञापनात्। एवं रीत्या अत्र भावघयन्तः एव उपदेश शब्दः गृहीतव्यः स एव भाष्यकार सम्मतः वर्तते। किंच उपदेशे जन्नासिकित् इत्यत्र चेत् उपदेश शब्दः तत्र भावघयन्तः नास्ति कर्णघयन्तः वर्तते भावघयन्तः वर्तते इति कर्मघयन्तः वर्तते इति स्वीक्रियते चेत् तत्रापि हानि यतोहि उपदेशे ततः इति सूत्रे एवं आदेश उपदेशे सिद्धि इति सूत्रे च उपदेश शब्दः भावघयन्तः एव सर्वसम्मतः एवं सर्वसम्मतत्वात् अत्र उपदेश शब्दः भावघयन्तः एव स्वीकरणीयः कर्णघयन्तः न स्वीकरणीयः। एवं रीत्या भट्टोजी दीक्षितः अत्र प्रतिपादितवान्। एवं अग्रेपि उपदेशजनासिक इति व्याख्यान विषये प्रसंगे तत्र यद्यपि तत्र व्याख्याति प्रौढमनोरमाकारः यद्यपि अत्र उजीव्यत्वात् अनुनासिक संज्ञा प्रथमं वक्तुमुचिता तथापि नासिकाम् अनुगतः इति योगाश्रयणेन गतार्थत्वात् अनुनासिक संज्ञा सूत्रं मंद प्रयोजन ध्वनयितुं नेह उपन्यस्तम् अर्थात उपदेशे जन्नासिक इति सूत्रस्य शाब्दबोधः कथं भवितुमर्हति। यतोहि शाब्दबोध विषये तत्र अयं पक्षः वर्तते यत् वाक्यार्थबोधे पदार्थज्ञानं कारणं वाक्यार्थबोध विषये तत्र पदार्थज्ञानं कारणं भवति। अत्र उपदेशे इति पदार्थः अनुनासिक पदार्थः इति पदार्थः उपदेशे इति पदार्थस्य ज्ञानं वर्तते इति पदार्थस्य ज्ञानं वर्तते किन्तु अनुनासिक इति पदार्थस्य ज्ञानं नास्ति। अतः उपदेशे जन्नासिक इति सूत्रस्य शाब्दबोधः एव भवितुमर्हेत् तेन इति संज्ञायाः ज्ञानमपि न भवितुमर्हेत्। फलतः किं करणीयम् एतत् सूत्रात् प्राक् एव मुखनासिका वचनोनासिका इति सूत्रं करणीयं तेन अनुनासिक इत्यस्य ज्ञानं स्यात्। अनन्तरं उपदेशजन्नासिक सूत्रस्य वाक्यार्थबोधः स्यात्। यदा वाक्यार्थबोधः स्यात् तदा तेन इति संज्ञायाः ज्ञानं स्यात्। एवं रीत्या अत्र उपदेशे जन्नासिक इति सूत्रात् प्राक् मुखनासिका वचनो नासिकः इति सूत्रं कथं न कुरुतः इति सूत्रं कथं न उपदिष्टं भगवता भाष्य सूत्रकारेण एवं अत्र प्रश्नः भवति। एतस्य विषये एव भट्टोजी दीक्षितः प्रतिपादयति यद्यपि अत्र उपजीव्यत्वात् अनुनासिक संज्ञा प्रथमं वक्तुमुचिता। अनुनासिक संज्ञा प्रथमं वक्तुमुचिता इत्यस्य किं तात्पर्यम् अर्थात् मुखनासिका वचनोनासिका इति सूत्रं पूर्वम् उपदिष्टं स्यात् इति प्रश्नः तत्र कथनस्य आशा। तथापि कथं न कृतः अत्र उच्यते अत्र अनुनासिक शब्दः यः वर्तते सः यौगिकः नासिकाम् अनुगतः इति अनुनासिक तो यौगिकत्वात् तस्य ज्ञानं स्वतः एव भवति। अनुनासिक पदार्थ ज्ञानाय मुखनासिका वचननासिका सूत्रस्य अत्र आवश्यकता नास्ति। एवं रीत्या तथापि नासिकाम् अनुगतः अनुनासिकः इति योगाश्रयणेनैव गतार्थत्वात् अनुनासिक संज्ञा सूत्रम् अत्र मंद प्रयोजन इति ध्वनयितुम् अर्थात् तत् प्रयोजनं तु वर्तते किन्तु एतत् सूत्रस्य वाक्यार्थबोधनार्थं तस्य आवश्यकता नास्ति। योगेनैव तस्य ज्ञानं भवितुमर्हति इति विचाराय सः अत्र तादृशः अत्र नोक्तं तत् सूत्रम्। अत्र पुनः प्रश्नः भवति
यरो नासिको नासिको वा इत्यादौ स्वरूपग्रहणाभावस्तु पशुः अपत्यम इत्यादिवत् इति ध्येयम्। नारणे उपदेशे इति किम्? अत्र प्रश्नः भवति उपदेशे इति किम्? एतस्मिन् सूत्रे उपदेशे इति ग्रहणस्य किं तात्पर्यं? तत्र भाष्ये अयं प्रसङ्गः समागतः भवद्भिः सर्वैः श्रुतः वर्तते। उपदेशे इति किम्? अभ्र आम् अपः अत्र आम् इत्यत्र इत्यस्य अनुनासिकस्य इति संज्ञा न भवेत्। एतदर्थम् अत्र उपदेशग्रहणं कृतम्। उपदेशशब्दस्य ग्रहणम् अत्र विहितं वर्तते। एवं ऊयः ऊ इत्यत्र ऊयः इत्यस्थाने ऊ इति विधानं भवति। तत्र ऊ इति तु उपदेशे वर्तते अनुनासिका, तर्हि अस्य संज्ञा कथं भवति? अत्र उच्यते विधानसामर्थ्यात्। यतोहि ऊयः ऊ इति यद् विधानं वर्तते तस्य चेदपि संज्ञा स्यात्, तर्हि ऊ विधानमेव व्यर्थं स्यात्। ऊयः ऊ इति सूत्रमेव व्यर्थं स्यात्। फलतः अत्र ऊ इति सूत्रस्य विधानसामर्थ्यात् अत्र तस्य संज्ञा न भवति। तर्हि अत्र एतस्य आवश्यकता का वर्तते? तथापि उत्तरार्थम् अवश्यं कर्तव्यम् उपदेशग्रहणम्। उत्तरार्थं तत्र उपदेशग्रहणस्य उत्तरार्थम् अर्थात् हलन्त्यम् इत्यादि सूत्रेषु उत्तरार्थम् अत्र उपदेशग्रहणं करणीयम् इति स्पष्टप्रतिपत्तये अत्र अर्थात् उपदेशस्य आवश्यकता नास्ति। अभ्राम् अपाम् इत्यत्र विधानसामर्थ्यादेव वारणं भवितुमर्हति। तर्हि उपदेशपदस्य अत्र उपदेशजनासिक इति सूत्रे ग्रहणं किमर्थं वर्तते? एतस्य समाधानं दत्तं हलन्त्यम् इत्यादि सूत्रे अनुवर्तनार्थम्। अत्र किमर्थं कृतं? तत्रैव कृतं स्यात्। तो स्पष्टप्रतिपत्ति यहैव कृतम् एवं रूपेण समाहितम्। उपदेशजनासिक इत्यत्र अच् इत्यस्य ग्रहणस्य का आवश्यकता? अत्र उच्यते मनिनः मकारस्य मापो। अत्र मनिन् इत्यत्र यः मकारः वर्तते सोऽपि अनुनासिकः। ङ यण नम एते अनुनासिकाः सन्ति। यथा पूर्वमस्माभिः उक्तम् आसीत् यत् अक्षु तत्र सर्वे अचः तत्र अनित्यम् अनुनासिकाः भवन्ति, अनुनासिकाः भवन्ति। एवमेव तत्र यवलाः ये सन्ति तेपि अनित्यम् अनुनासिकाः, ते अनुनासिकाः अपि भवन्ति, अनुनासिकाः अपि भवन्ति। किन्तु गण ङ यण नम एते पञ्च वर्णाः तत्र नित्यम् अनुनासिकाः भवन्ति इति कृत्वा यतोहि अतएव तत्र उक्तं वर्तते तत्र यम गणनानुनासिकाः एवम् अत्र एतेषां तत्र मकारस्य इति संज्ञा न स्यात्। तदर्थम् अत्र अच् इति विहितं वर्तते। प्रतिज्ञानाशिक्याः पाणिनीयाः इति लिखितं वर्तते। एतस्य कः आशयः इत्यविचारः भवति। प्रतिज्ञायते इति प्रतिज्ञातश्च उपसर्गे इति कर्मणि अङ् प्रतिज्ञानाशिक्यं येषां ते इति प्रतिज्ञानाशिक्याः पाणिनीयाः एव रूपेण एतस्य विग्रहः वर्तते। एतस्मिन् विषये कश्चन इत्थं व्याख्यातवान् यत् समधिगम्ये प्रतिज्ञा शब्दस्य लक्षणा वर्तते। प्रतिज्ञा समधिगम्ये अर्थात् प्रतिज्ञा यस्य ग्रहणं भवति तस्मिन् अर्थविशेषे प्रतिज्ञा शब्दस्य ग्रहणं तत्र लक्षणा भवति। तो एतादृशं यत् क्लिष्टं व्याख्यानं तस्य आश्रयणं न करणीयम् इति उक्तवान् भट्टोजीदीक्षितः। स अग्रेपि कथयति पाणिन्युपज्ञं व्याकरणम् इत्यत्र तु लक्षणां विनैव तत्र तस्य ग्रहणं भवति, तथैव अत्रापि लक्षणायाः आश्रयणस्य आवश्यकता नास्ति। यद्यपि सूत्रकार कृता अनुनासिक पाठः इदानीं परिभ्रष्टः, तथापि वृत्तिकारादि व्यवहार बलेन यथा कार्यं प्राक् स्थिता इत्यन्यते इति भावः। अत्र उच्यते एते वर्णाः अनुनासिकाः सन्ति, एते वर्णाः अनुनासिकाः न सन्ति इत्यत्र किं प्रमाणं? कथं ज्ञानं स्यात् यत् एते वर्णाः सन्ति एते न सन्ति? एतस्मिन् विषये तत्र भट्टोजीदीक्षितः व्याख्याति
यत् पूर्वम अर्थात पाणिनि समये एवं भूतानां शब्दानां पाठः आसीत् यत् अयं वर्णः अनुनासिकः अयं वर्णः नासिकः अथवा तत्र उच्चारणे एतादृशी पद्धतिः आसीत् यत् सर्वे तत्र जानन्ति स्म यत् अयं वर्णः अनुनासिकः अयम् अनुनासिकः। इदानीं तु तादृशः पाठः अथवा तादृश अध्ययन प्रक्रिया या वर्तते यत्र वर्णानाम् अनुनासिकस्य ज्ञानं तत्र पाठे भवेत् तथा ज्ञानं तथा पाठः इदानीं परिभ्रष्टः वर्तते अर्थात् तादृशी शिक्षा प्रणाली एव तत्र नास्ति। यद्यपि वेदे तथा वर्तते किन्तु वेदे केवलं वेदशब्दानामेव वर्तते तत्र लौकिकशब्दानां तथा नास्ति विचारः। तर्हि कथं लौकिकशब्दानां विषये ज्ञानं स्यात् अयं वर्णः अनुनासिको वा अननुनासिको वा यतोहि पाठः तथा भ्रष्टः वर्तते। अतः अत्र किं करणीयं तदा उच्यते वृत्तिकारादिव्यवहारबलेन अर्थात् तत्र वार्तिककारस्य भाष्यकारस्य शास्त्रेण यत्र क्वचित् तादृशः व्यवहारः कृतः तेन व्यवहारेणैव तत्र ज्ञानं भवति। यथा प्रत्ययः इति सूत्रं वर्तते प्रत्ययः इति प्रत्ययशब्दः सुप्रत्ययस्य विधाने उकारस्य इति संज्ञा चेत् न स्यात् तर्हि प्रत्ययः इति स्वरूपमेव सूत्रस्य न स्यात्। अनेन ज्ञायते सुघटकः यः उकारः सः अनुनासिकः। एवं रीत्यैव तत्र प्रत्येकं वर्णानां तत्र अनुनासिकस्य ज्ञानं करणीयं भवति। एतदेव तात्पर्यं वर्तते प्रतिज्ञानुनासिक्याः पाणिनीयः इत्यस्य। अतएव अत्र प्रतिज्ञासमधिगम्ये अने एवं तत्र प्रतिज्ञानुनासिक्यं येषां ते प्रतिज्ञानुनासिक्याः। एवं रीत्या भट्टोजीदीक्षितेन एतस्य ग्रन्थस्य व्याख्यानं विहितम्। अत्र हरिदीक्षितः यद्यपि तत्र उपदेशनासिक इति विषये किञ्चित् भिन्नतया नोक्तवान् ग्रन्थमे व्याख्यातवान् किन्तु यत्र उपदेश शब्दस्य विचारः वर्तते तत्र तथा तस्य व्याख्यानं किञ्चित् भिन्नं वर्तते। हरिदीक्षितः तत्र स्वीकरोति यत् उपदेश इत्यत्र कर्णे पूर्वगदिश धातुः कर्णे घ एव वर्तते भावे घय नास्ति। कथं तत् व्याख्यानं विदधाति कीदृशं तस्य व्याख्यानसरणिः वर्तते कीदृशी अत्रोच्यते। सः तत्र कथयति अत्र व्याख्यानप्रसंगे यत् धातु सूत्र गणोणादि वाक्यलिंगानुशासनम आगम प्रत्यादेशो उपदेशा प्रकृत इत्यर्थः उपदेशत्वम उपदेश शब्द व्यवहार इत्यर्थः धातोरिति प्रत्ययेभ्यः उडादेरपि अत्र अपि शब्दार्थः वाक्य शब्देन वार्तिकं शीं लण चोरट उण आचारे वगल्भ धूट अण अनंग इत्युदाहरणानि आदिपदेन गृहीतव्यानि। उपदेश संज्ञा उपदेश पदम योगरूढ़म येषु इति भावः ननु संज्ञा शब्देन व्यवहारः एव अभिमतः अतः आमिति न च अकारोच्चारण व्यर्थम तेन अस्मत् पक्ष ज्ञापनस्यैव औचित्यादिति भावः अर्थात् तत्रापि भावगहन्तः एव उपदेश शब्दग्रह्य इति तथा विचारः वर्तते। आदिना यकारादि चुंचुक चणपाद इत्यादिषाम् एतेषां संग्रहः भवति। अत्र आदे उपदेशाभावात् अर्थात आदेशस्य उपदेशाभावात् इति तात्पर्यम्। ततो धातु संज्ञा लू इति शब्दस्य धातु संज्ञा का केवल अशो यत् कार्यं लभते इति भावः। नन्वत्र सूत्र साहचर्यात् धात्वागम प्रत्ययादि शब्देन तद्बोधक पाणिन्यादि पठितानुपूर्वीकाणां ग्रहणं तेषां धात्वादि व्यवहारस्तु भावी संज्ञा विषय घटितत्वेन धातु पाठित व्यवहारवत् इति चेत न
आद्योच्चारण विषयाणामेव एव सिद्धे एतस्य अनुपयोगता इत्येव रुचः अपि च एवं रूपेण केवलं ग्रंथम पोषयति। अग्रे अलोन्त्यस्य इति सूत्र विषये वक्ति उपधा अलोन्त्यत्र अलोन्त्यात् पूर्व उपधा अलोन्त्य सूत्र अलोन्त्यात् अर्थात अत्र अलोन्त्यस्य इति सूत्रेण अस्ति अलोन्त्य सूत्रेण अलोन्त्यात् पूर्व उपधा उधा संज्ञा सूत्रे इत्यर्थः एवं तत्र व्याख्यानं भवति। अत्र लोपश्च इति विषये व्याख्याति तत्र हरिदीक्षितः लोप श इति भिन्नं पदं श इति च पूर्वस्य स्युतेन शकारः असंदेहाय झल पर संयोगादि परत्वे उसको इत्यस्य न प्रवृत्ति भवति। झलाम जस इत्यादि जस्तस्य इव शकारस्य धात्वाद्यन्तत्वाभाव स्पष्ट एव अर्थात धात्वादिगणे तस्य पाठः नास्ति। किंच नमो वरिवश्चित्र इत्यादिपि इत्यस्यापि असंग्रहः एतस्मिन् पक्षे एषु एतस्य रूढि इत्युक्ते परिगणनाया एव लाभात् एवं रूपेण तत्र व्याख्यातम्। अत्र उच्यते भाष्यरीत्या करण व्युत्पत्त्यैव सर्वसंग्रहात् इति भावः। उपदेशता प्रयोजकेति योगमात्र स्वीकारे योग उपदेशता उपदेशकरणता नहि तत्प्रयोजधात्वादि भवति इति तद्विरोधः। संज्ञात्वे तु उपदेशता उपदेश शब्दत्वम् उपदेश शब्दस्य शब्दपरत्वात् तदवच्छिन्नस्य प्रयोजकं तु रूढ्यतावच्छेदकतया धातुत्वादि अर्थात रूढ्यतावच्छेदकतया तत्र धातुत्व सूत्रत्यादि रूपेण तदवच्छेदकतया तेषां सर्वेषां ग्रहणं भवितुम् अर्हति इति तात्पर्यम्। तो एवं अत्र अनेन करण व्युत्पत्त्या एव तत्र स्वीकृतिः तत्र स्वीकृता वर्तते। अत्र सम्यक्तया व्याख्याति सः अत्र एतस्मिन् विषये तत्फल लोपस्य सामर्थ्यात् अभावे इत्थमपि फलाभावान्न नेत्वम् इत्यस्य तात्पर्यम् उचितं विधान सामर्थ्यात् नेत्वम् इत्यर्थः। ननु अभ्रम अटिता इत्यत्र अनेकानुबन्धः इति पक्षे आदितस्य इति प्रतिषेधः फलम् न च लोपाभावे इति महासंज्ञाकरणात् संज्ञापि न इति वाच्यं महासंज्ञैव लोपसिद्ध्या तस्य लोप इत्यस्य वैयर्थ्यापत्तेः इक इत्यादौ कार्यश्रवणानापत्तेश्च। अर्थात् एतस्य तात्पर्यम् इत्थं वर्तते अत्र शङ्कते यत्र अभावम् अटितः इत्यत्र अनेकानुबन्धः इति पक्षे आदितस्य इत्यत्र इत्संज्ञायां जातायाम् औ इत्यस्य अत्र ईट् प्रतिषेधः स्यात् आदितस्य सूत्रेण ईडागमः न स्यात् इति अभावम् अटितः इत्यत्र दोषः इति फलं भवति उपदेश शब्दस्य। तत्रोच्यते लोपाभावे इति महासंज्ञाकरणात् अत्र यतोहि संज्ञा न भवति अतः अत्र तत्र ये लोपः न भवति इति कृत्वा अत्र संज्ञापि न स्यात्। महासंज्ञैव लोपसिद्ध्या तस्य लोपः इत्यस्य वैयर्थ्यापत्तिश्च इक इत्यादौ ककारादि श्रवणानापत्तिश्च। इक इत्यादौ इत्यस्य तात्पर्यं वर्तते इक इत्यत्र अर्थात ककारस्य श्रवणानापत्तिश्च तस्यापि लोपः स्यात्। अनुबन्धः एकान्तत्वमेव इति मुख्य पक्षे तु दोषाभावः तदा ही मुख्ये अवयवनी अन्य पदार्थे बहुब्रीहि न च अयम् अकारः हठधातोः अवयवः अदोषात्। एवं रीत्या अत्र उपदेश शब्दः करणघयन्तः इत्यपि तस्य तात्पर्य आयाति किन्तु एतस्मिन् विषये भाष्यकारस्य यत् कथनं वर्तते अथ च कैयठस्य यत् कथनं वर्तते तद्रीत्या अत्र उपदेश शब्दः करणघयन्तः नास्ति अपितु तत्र भावघयन्तः एव वर्तते। यद्यपि अयं तत्र शब्दरत्नकारः हरिदीक्षितः अत्र उपदेश शब्द विषये इत्थं वक्ति यत् करणघयन्तः उपदेश शब्दः अत्र गृह्णीयः
अत्र भाष्यकारस्य कृत्यल्युटोबोलो इति बाहुल्कात् यद् वर्तते अयमे पक्षः ध्यायान् इति वक्ति तथापि सः पक्षः एतस्य मते तत्र उचितः नास्ति इति कृत्वा भावगयन्तः एव तत्र उपदेशशब्दः ग्रहीतव्यः इत्यवरूपेण कैयटः व्याख्यातवान्। एतस्मिन् प्रसङ्गे तत्र नागेशभट्टस्यापि कथनं वर्तते, श्वः एतस्मिन् विषये तत्र विचारः भविष्यति। अधुना अद्य विरमते। सर्वेभ्यो नमः। जयतु भारतं, जयतु संस्कृतम्।